श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 38 सर्गः। प्रतिगृह्य च तत्सर्वम् उपायनमुपाहृतम् वानरान् सान्त्वयित्वा च सर्वानेव व्यसर्जयत्। विसर्जयित्वा स हरीन् सहस्रान् कृतकर्मणः मेने कृतार्थमात्मानं राघवं च महाबलम्। स लक्ष्मणो भीमबलं सर्ववानरसत्तमम् अब्रवीत् प्रसृतं वाक्यं सुग्रीवं सम्प्रहर्षयन्। किष्किन्धाया विनिष्क्राम यदि ते सौम्य रोचते। तस्य तद्वचनं श्रुत्वा लक्ष्मणस्य सुभाषितं सुग्रीवः परमप्रीतः वाक्यमेतदुवाचः। एवं भवतु गच्छाम स्थेयं त्वच्छासने मया। तमेव मुक्त्वा सुग्रीवः लक्ष्मणं शुभलक्षणं विसर्जयामास तदा ताराद्याश्चैव योषितः। ये हीत्युच्चैर्हरिवरान् सुग्रीवः समुदाहरत् तस्य तद्वचनं श्रुत्वा हरयः शीघ्रमाययुः। बद्धाञ्जलिपुटाः सर्वे ये स्युः स्त्रीदर्शनक्षमाः। तानुवाच ततः प्राप्तान् राजार्कसदृशप्रभः उपस्थापयत क्षिप्रं शिबिकां मम वानराः। श्रुत्वा तु वचनं तस्य हरयः शीघ्रविक्रमाः समुपस्थापयामासुः शिबिकां प्रियदर्शनाम्। तामुपस्थापितां दृष्ट्वा शिबिकां वानराधिपः लक्ष्मणारुह्यतां शीघ्रम् इति सौमित्रिमब्रवीत्। इत्युक्त्वा काञ्चनं यानं सुग्रीवः सूर्यसन्निभम् बहुभिर्हरिभिर्युक्तम् आरुरोह स लक्ष्मणः। पाण्डुरेणातपत्रेण ध्रियमाणेन मूर्धनि शुक्लैश्च वालव्यजनैः धूयमानैः समन्ततः। शङ्खभेरीनिनादैश्च वन्दिभिः चाभिनन्दितः निर्ययौ प्राप्य सुग्रीवः राज्यश्रियमनुत्तमाम्। स वानरशतैस्तीक्ष्णैः बहुभिः शस्त्रपाणिभिः परिकीर्णो ययौ तत्र यत्र रामो व्यवस्थितः। स तं देशमनुप्राप्य श्रेष्ठं रामनिषेवितम् अवातरन्महातेजाः शिबिकायाः स लक्ष्मणः। आसाद्य च ततो रामं कृताञ्जलिपुटोऽभवत्। कृताञ्जलौ स्थिते तस्मिन् वानराश्चाभवंस्तथा। तटाकमिव तं दृष्ट्वा रामः कुड्मलपङ्कजम् वानराणां महत्सैन्यं
सुग्रीवे प्रीतिमानभूत् पादयोः पतितं मूर्ध्ना तमुत्थाप्य हरीश्वरम् प्रेम्णा च बहुमाना च राघवः परिषस्वजे परिष्वज्य च धर्मात्मा निषीदेति ततोऽब्रवीत् निषण्णं तं ततो दृष्ट्वा क्षितौ रामोऽब्रवीत् ततः धर्ममर्थं च कामं च काले यस्तु निषेवते विभज्य सततं वीरा स राजा हरिसत्तमा हित्वा धर्मं तथार्थं च कामं यस्तु निषेवते स वृक्षाग्रे यथा सुप्तः पतितः प्रतिबुध्यते अमित्राणां वधे युक्तः मित्राणां संग्रहे रतः त्रिवर्गफलभोक्ता च राजा धर्मेण युज्यते उद्योगसमयस्त्वेषः प्राप्तः शत्रुनिषोदन सञ्चिन्त्यतां हि पिङ्गेश हरिभिः सह मन्त्रिभिः एवमुक्तस्तु सुग्रीवः रामं वचनमब्रवीत् प्रणष्टा श्रीश्च कीर्तिश्च कपिराज्यं च शाश्वतं त्वत्प्रसादान्महाबाहो पुनः प्राप्तमिदं मया तव देव प्रसादाच्च भ्रातुश्च जयतां वरा कृतं न प्रतिकुर्याद्यः पुरुषाणां हि दूषकः एते वानरमुख्याश्च शतशः शत्रुसूदना प्राप्ताश्चादाय बलिनः पृथिव्यां सर्ववानरान् वृक्षाश्च वानराः शूराः गोलाङ्गूलाश्च राघव कान्तारवनदुर्गाणाम् अभिघ्ना घोरदर्शनाः देवगन्धर्वपुत्राश्च वानराः कामरूपिणः स्वैः स्वैः परिवृताः सैन्यैर्वर्तन्ते पथि राघव शतैः शतसहस्रैश्च वर्तन्ते कोटिभिस्तथा अयुतैश्चावृता वीरा शङ्कुभिश्च परन्तपा अर्बुदैरद्भुतशतैः मध्यैश्चान्त्यैश्च वानराः समुद्राश्च परार्थाश्च हरयो हरियूधपाः आगमिष्यन्ति ते राजन् महेन्द्रसमविक्रमाः मेघपर्वतसङ्काशाः मेरुविन्ध्यकृतालयाः ते त्वामभिगमिष्यन्ति राक्षसं ये सबान्धवम् निहत्य रावणं युद्धे ह्यानयिष्यन्ति मैथिलीम् ततः समुद्योगमवेक्ष्य वीर्यवान् हरिप्रवीरस्य निदेशवर्तिनः बभूव हर्षाद्वसुधाधिपात्मजः प्रबुद्धनीलोत्पलतुल्यदर्शनः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 38 सर्गः।